ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद्
भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः।
सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं
सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं
रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने
लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति।
ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः
इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि
सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः।
सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं
ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं
विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचंद्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने
दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ओम ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति।
ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः।
इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि
सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नविहुविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः।
सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविहुविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यति।